विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्न आशुभ। यजुर्वेदे सप्तमाध्यायस्य सारांशः उच्यते। सारांशः कस्मात्? ये यजुर्वेदे छात्राः भवन्ति शास्त्रे कक्षायाम् उत वा आचार्य कक्षायां, तेषां कृते अयं प्रश्नः भवति यत् सप्तमाध्यायस्य विषयः लेखनीयः, सप्तमाध्यायस्य सारांशो लेख्यः। सप्तमाध्याये के विषयाः सन्ति, कथं तावत् तेषाम् उपस्थापनं भवेत्। सप्तमाध्यायः अग्निष्टोम यागस्य कृते समर्पितः वर्तते। यतो हि अग्निष्टोमे बहवः अवयवाः भवन्ति, अनेकाः क्रियाः सम्पाद्यन्ते। तत्र सोमरसस्य प्रामुख्येन प्रयोगः दृश्यते। सप्तमाध्याये 48 मन्त्राः संकलिताः पठिताः विद्यन्ते। 48। तत्र प्रथमः मन्त्रः वाचस्पतये पवस्व विष्णो अग्निशुभ्याङ्गवस्ति पूतः देवो देवेभ्यः पवस्व जेखां भागोऽसि। 48 मन्त्राः सन्ति। ते मन्त्राः ग्रहग्रहणमन्त्राः विद्यन्ते। ग्रहग्रहणमन्त्राः किं सन्ति? काष्ठस्य पात्रविशेषे सोमरसस्य स्थापनं ग्रहणं, तत्कृते यानि पात्राणि काष्ठनिर्मितानि पृथक् पृथक् परिमितानि, आकारेणापि पृथक् पृथक् यानि भवन्ति, तेषां पात्राणां संग्रहणे संकलने अत्र प्रामुख्येन मन्त्राः अधिगताः। अत्र विशेषः वर्तते यत् सोमयागे प्रातः शवनं, माध्याह्ने शवनं, तृतीयं शवनं च। अस्मिन् सप्तमे अध्याये प्रातः शवनस्य माध्याह्न शवनस्य मन्त्राः कथिताः पठिताः विद्यन्ते। तर्हि वाचस्पतये पवस्व विष्णु अग्निं शुभ्याङ्गवस्ति पूतः देवो देवेभ्यः पवस्व जेखां भागोऽसि। द्वितीयं ग्रहणाति ग्रहग्रहण मन्त्राः विद्यन्ते। प्रथम द्वितीय ग्रहणे क्रमेण विनियोगः। अत्र प्रयोग माध्यमेन 2 मन्त्रो वर्तेते। तर्हि वाचस्पते किं गृह्णाति? तो उपयामग्रहीतोऽसि, उपयामग्रहीतोऽसि इति मंत्र अंशः सर्वत्र आदौ योज्यम् इति वर्तते। अतः प्राणो वै वाचस्पतिः। त्वं वाचस्पतये उपांशुग्रहस्य ग्रहणम्, उपांशुग्रहस्य ग्रहणम्, उपांशु वै प्राणः, उपांशुग्रहस्य ग्रहणं प्राणो वै वाचस्पतिः। प्राणः वाचस्पतिः वर्तते। वाचस्पतये पवस्व वृष्णो अग्निं शुभ्याङ्गवस्ति। अंशुग्रहस्य ग्रहणाय प्रयुक्तोऽयं मन्त्रः। यो हि वाचस्पतिः अत्र वाचस्पतये चतुर्थैकवचने प्रयुक्तः वर्तते। तब वाचस्पतये अर्थात प्राणाय, प्राणदेवाय
त्वाम अहम गृह्णामि गभस्तिपूत पवस्व क्षरस्व गच्छस्व शुद्धो भव पुनि पवने इत्यस्मात् धातुः पवस्व शुद्धो भव। सोमरसः मधुरस्वरयुतः सौम्य स्वभावयुतः वर्तते। मधुमतीर्ण इखस्कृधि जत्ते सोम सोमादाभ्यन्नामजाग्रवे तस्मै ते सोम सोमाय स्वाहा। पार्थिवेभ्यः मनस्त्वाष्टुभ्यः स्वाहा उपांशुग्रहः स्वांकृतोऽसि विश्वेभ्यः इन्द्रियेभ्यः। अयम उपांशुग्रहः किं वर्तते? स्वयमेव उत्पन्नः वर्तते। स्वयमेव उत्पन्न स्वांकृत स्वयं कृतः असि। स्वयमेव उत्पन्नः नान्यः कश्चित् तस्य उत्पादकः विभाति। प्राणा वै अस्य एष ग्रहः स स्वयमेव कृतः। प्राणः स्वयमेव कृतः भवति, न कश्चित् प्राणम् उत्पादयति इति एषा श्रुतिः वर्तते। शतपथब्राह्मणे एषा पंक्तिः वर्तते। त्वं स्वांकृतोऽसि स्वेनैव कृतः भवसि, स्वयमेव उत्पन्नोऽसि। किमर्थं? त्वां मया स्वीकृतोऽसि। कथं मया स्वीकृतः? स्वीकरणे को हेतुः? दिव्येभ्यः दिव्येभ्यः देवजन्मनि स्थितेभ्यः। तो दिव्येभ्यः इंद्रादि दिव्येभ्यः दिव्य स्थाने जे बसन्ति ते दिव्याः देवगणाः। पार्थिवेभ्यः पार्थिवाः वयं मनुष्यादयः मरणधर्माणः मनुष्यजन्मनि स्थितेभ्यः सर्वेभ्यः इन्द्रियेभ्यः। इन्द्रियेभ्यः इन्द्रियाणां हिताय। सोमः इन्द्रियाणां हितकारकः भवति। तस्मात् उपांशुग्रहस्य ग्रहणम् अत्र प्रयुक्तः वर्तते। अनेन प्रकारेण तु मध्ये मध्ये मंत्रस्य स्थापनं कृत्वा कश्चित् अंशः तस्य यत् व्याख्यानभागः वर्तते तस्यापि संयोजनं कर्तव्यम्। अंतस्ते स्वांकृतोऽसि विश्वेभ्यः इन्द्रियेभ्यो दिव्येभ्यः। पुनः अस्य मंत्रांशस्य पाठः वर्तते। उपोते अंधो द्वितीयः पुरोरुक् अपगृह्य पुनरिन्द्राय इति। द्वितीयः वर्तते अयं वां मित्रा वरुणा। अन्यः ग्रहः वर्तते मित्रा वरुणाभ्यां। मित्रा वरुणौ देवते। अस्य ग्रहस्य मैत्रा वरुणस्य पुरोरुक्। मैत्रा वरुणमयं वां जुवां मैत्रा वरुणं ग्रहं गृह्णीयात्। तस्मात् अयं वां मित्रा वरुणा सुतः सोमरताव्रध ममेदिह श्रुतगुं हवम्। ममेदिह श्रुतगुं हवम्। मित्रा वरुणाभ्यां कृते रायावयगुं ससवागुं सोमदेम पैशास्त्रीणि ते। अयं भावः यो हि सोमरसः गृहीतः वर्तते तस्मिन् सोमरसे कुशपत्रद्वयं दत्वा तस्मिन् मध्ये गोदुग्धस्य धारणं क्रियते। गोदुग्धमपि सोमे सम्मेलनं क्रियते। गोदुग्धस्य सम्मेलनेन सोमस्य संस्कारः वर्धते भवति। तस्मात् आश्विनं गृह्णाति यावांकसा मधुमत्यश्विना मित्रा वरुणाभ्यां। तो यावांकसा मधुमत्यश्विना शून्यतावती इति मित्रा तो अश्विभ्यां कृते। अश्विनौ देवभिषजौ स्तः देवानां चिकित्सकौ दो राजानौ। तो अश्विना
अश्विभ्यां कृते अयं ग्रहः प्रवर्तितः वर्तते। मधुमत्यश्विना शून्यतावती तया यज्ञं मिमिक्षतम्। तब कथम उपयामगृहीतो अश्विभ्याम् उपयामगृहीतः यह हि मंत्रांशः वर्तते तस्य संयोजनं सर्वत्र कर्तव्यमेव इति आदौ एव उपदिष्टः वर्तते। अतः कसा वाक् मधुमती मधुब्रह्म संबंधिनी वाक् किं वर्तते। तो उपनिषदि एका आख्यायिका अस्ति, यस्याम् आख्यायिकायाम् इमौ द्वौ भिषजौ देवचिकित्सकौ अश्विनौ मधुविद्यायाः संपादकौ भवतः मधुविद्यायाः अध्येतारौ भवतः। तस्मात् तो मधुमत्यश्विना सुनृतावती मधुविद्यायाः उपासकौ इमौ भवतः। तस्मात् तम प्रत्नथा शुक्रं गृह्णाति शुक्रग्रहस्य ग्रहणे विनियुक्तः शुक्रं गृह्णाति। अच्छिन्नस्यते देव सोम सुवीर्यस्य रायस्पोखस ददितारः श्याम रायस्पोखस्य ददितारः श्याम। किं भवति तो सोमरसस्य पानेन सोमरसस्य होमेन यजमानः अपि बलपुष्टः धनयुक्तः सौन्दर्ययुतः भवति जायते। यजमानस्य श्रीः वर्धते यजमानः श्रीसम्पन्नो भवति। अत्रैव मंत्रांशे एकः उत्कृष्टः मंत्रः सा प्रथमा संस्कृते विश्ववारा स प्रथमो वरुणो मित्रो अग्निः। सा प्रथमा संस्कृतिर्विश्ववारा स प्रथमो वरुणो मित्रो अग्निः। सा प्रथमा संस्कृति यज्ञ संस्कृति प्रथमा उत्कृष्टा प्रथमा संस्कृति वर्तते परंपरा वर्तते वैदिकी आस्था वर्तते। सा प्रथमः सोम सत्कारः क्रियते सोमक्रये। सोमः राजत्वेन प्रविशति राजा वर्तते। वनस्पतीनां राजा ब्राह्मणानां राजा सोमः। सोमः ब्राह्मणानां राजा वेदज्ञानां राजा वनस्पतीनां राजा। तस्य सत्कारः अतिथि सत्कारयुतेन भवति। अतिथिः सर्वदा सत्करणीयः पूज्यः दानयोग्यः। तस्मात् सा प्रथमा संस्कृतिः विश्वैः कथं भूता संस्कृतिः। कश्चित् वदति इयं मदीया अस्मदीया संस्कृति कथं तब विश्ववारा संस्कृतिः विश्वैः सर्वैः ब्रीयते ऋत्विग्भिः इति विश्ववारा। आहुतिभिश्च वा वृणोतीति इति विश्ववारा। महीधरस्य व्याख्यायां किंचित् वैशिष्ट्यं वर्तते। यत् सर्वैः ब्रीयते इत्युक्ते किं तो विश्वैः सर्वैः ऋत्विग्भिः अनृत्विग्भिः ऋत्विग्भिः अनृत्विग्भिः समासः नहीं समासः। जे याज्ञिकाः न सन्ति तैः अपि यज्ञ विद्यायां येषाम् आदरः न
विद्यते तैः अपि वृता संस्कृतिः व्रियते यत्र सोमः सा विश्ववारा संस्कृतिः। अयं भावः यस्यां संस्कृतौ सोमस्य प्राथम्यं वनस्पतिः प्राथम्यं सोम इत्युक्ते सामान्येन ज्ञानं सोमः दिव्यः पदार्थः वैदिकः पदार्थः उत्तमः। यः सोमः मतीनां जनिता आयुष्यवर्धकः जीवनप्रदः तस्य सोमस्य कृते स प्रथमः वृतः भवति। सोमः सामान्य यदि चेत् सामान्यायां भाषायाम् उच्यते चेत् सोमः जलपदार्थः यत् शुष्कं जलं च तो शुष्क पदार्थः अग्नेः सोमः रस पदार्थः सोमस्य भवति। रसात्मकं यत् रूपं दृश्यते स सोमः भवति। यस्यां संस्कृतौ प्रथमः वरुणः मित्रः अग्निः। वरुणः अपां पति वरुणः रात्यधिष्ठानित्रिदेवता वरुणः यो हि सत्यस्य परिपालने दण्डयुतः भवति पाशयुतो भवति वरुणः। उत वा कस्यामपि संस्कृतौ प्राथम्येन वरुणः अर्थात् जलस्य यत्र जलं पानाय स्नानाय दानाय पवित्रीकरणाय जलमपेक्षते यत्र जलं नास्ति तत्र संस्कृते विकासः कथं स्यात्। तस्मात् वरुणः मित्रः प्रकाशमयः देवः सूर्यसदृशः। तब वरुणः रात्यभिमानी देवः मित्रः प्रकाशाभिमानी देवः अग्निः पार्थिवः अग्निः दिव्यो अग्नि वा। वरुणः मित्रः अग्निः त्रिभिः तत्त्वैः त्रिभिः पदार्थैः कस्यापि संस्कृतेः संरक्षणं संभवति। जलं प्रकाशः अग्निश्च यत्र सूर्यः नोदेति सूर्यस्य प्रकाशः सम्यक्तया नागच्छति तस्य शुचिता न भवति तस्य स्थानस्य वृद्धिः न संभवति तत्र अन्नादिकं न जायते। तस्मात् वरुणः मित्रः अग्निः। अनेन प्रकारेण मंत्राणां मध्ये मध्ये स्थापनं प्रयुज्यते भवति। अयं वेनश्चोदयत् प्रश्निगर्भः इति अयमपि मंत्रः वर्तते। सुप्रजाः प्रजाः एकः विशिष्टः मंत्रः 19तमः जे देवासो दिव्येकादशस्थ पृथिव्या मध्ये एकादशस्थ अप्सुक्षितौ महीनैकादशस्थ ते देवासो यज्ञमिमं जुषध्वम्। अत्र 63 देवाः
यश्रूयते देवाः त्रयस्त्रिंशत् संख्याकाः त्रयस्त्रिंशत् कोटयः दिव्ये दिवि अंतरिक्षे अपसुक्षितौ महिनेकादशस्ते देवासो यज्ञं ते सर्वे अपि देवाः त्रयस्त्रिंशत् देवाः इमं यज्ञं यज्ञं अहं संपादयामि तस्मिन् यज्ञे सर्वे देवाः आगच्छन्तु। तस्मात् उपयामगृहीतुषु उक्थ्यम उपगृह्णाति। चतुर्विंशतमः मंत्रः वर्तते मूर्धानं दिवः इति प्रसिद्धः मंत्रः। जत सप्तमे अध्याये तो पूर्णाहुते अपि मंत्रः पठितः वर्तते। मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमत आजातमग्निम् कविगुं सम्राजमतिथिं जनानामासन्नापातं जनयन्त देवाः। अस्यापि मंत्रस्य उपस्थापनमत्र वर्तते। तथा च विप्रुट्संज्ञकः अपि होमः भवति। विप्रुट्संज्ञकः होमः किं भवति? तो होम यदा क्रियते तर्हि प्रमादात् वा ज्ञानात् अज्ञानात् वा घृतस्य सोमस्य कश्चित् साधारणः अंशः भूमौ पतति। पतत्येव नूनं पतति। यत् पतति तस्य को उपयोगः? कः उपयोगः? तस्य तत्कृते प्रायश्चित्तार्थे होमः विप्रुट होमः श्रूयते। जस्ते विप्रसाम होमं जुह्वतीति। तवांशु खंडः रसेकदेशः स्कन्दति भूमो अन्यत्र वा पतति। तत्कृते तु होमः वर्तते विप्रुट होमः। अग्रे वर्तते प्राणाय मे वर्चोदा वर्चसे पवस्व्यानाय मे वर्चोदा वर्चसे पवस्सोदानाय मे वर्चोदा वर्चसे पवस्वाचे मे वर्चोदा वर्चसे। अनेन प्रकारेण मंत्रः वर्तते। अस्य मंत्रस्य श्रौतभाषायां श्रुतो अवकाशसंज्ञकाः मंत्राः इति पठिताः वर्तते। इमे मंत्राः प्राणाय मे वर्चोदा वर्चसे अवकाशसंज्ञकाः मंत्राः सन्ति। अवकाशसंज्ञकाः मंत्राः अवकाशसंज्ञकाः मंत्राः तान् वाचयेत्। आत्मने मे वर्चोदा उपांशुमग्रहीतोषि इंद्राग्नि आगतम्। अतः इंद्राग्नं ग्रहं गृह्णाति। यस्य ग्रहस्य इंद्रः अग्निश्च देवते भवतः सास्य देवता एकं सूत्रं वर्तते पाणिनेः। तस्मात् इंद्राग्नं ग्रहं गृह्णाति। ग्रहस्य द्वितीयः मंत्रः अपि विकल्पत्वेन पठितः। स मंत्रः आघाजे अग्निमिन्धते स्त्रीणन्ति बर्हिरानुखक। ओमासस्य विश्वे देवा एकः मंत्रः वर्तते विश्वेषां देवानाम् आवाहनाय। स च मंत्रः पितृकर्मणि अपि विश्वे देवानाम् आवाहने स्मर्यते। कोशो मंत्रः विश्वे देवास आगत शृणुताम इमगुं हवम् एदं बर्हिर्निखीदत। विश्वे देवास आगत विश्वे देवासः। विश्वे देवासः माने विश्वे देवाः सर्वे देवाः। यद्यपि पितृकर्मणि विश्वे देवसंज्ञकाः देवाः भवन्ति। ये पितृगणाः दिवंगताः विद्यन्ते तेषु पिता पितामहः प्रपितामहः
तदुपरि ये पितृसंज्ञकाः सन्ति वृद्धप्रपितामहादयः ते खलु किं भवति विश्वे देवकोटौ गच्छन्ति। ते चतुर्थ स्थाने स्थिताः ये भवन्ति ते खलु विश्वे देवसंज्ञकाः भवन्ति। अत्र तो प्रातः सवनस्य मन्त्रः सम्पूर्णः, अतः परं माध्याह्नदिन सवनस्य मन्त्रः प्रारभ्यते। स च मन्त्रः इन्द्रमरुत्वा इह पाहि सोमं यथा शार्जाते अपि वः सूतस्य। अतः प्रारब्धः मन्त्रः वर्तते। अनेन प्रकारेण सजोखा इन्द्र सगनो मरुद्भिः, इन्द्रस्य कृते वृत्रः सोमः, वृत्रः वृत्रं हतवान् इति वृत्रः। स यद्यपि सोमयागे विशेषेण तो इन्द्रस्य प्रामुख्येन स्तवनं भवति। स इन्द्रः कीदृशः, कथम इन्द्रस्य वैशिष्ट्यं भजते वेदे। संहितायां मन्त्रः वर्तते 49तमः। महा इन्द्रो नृपदाचार्यखनि प्रा उतद्विवरः अमीनः सहोभिः अस्मद्भ्यग्वा वृधे वीर्जायोरुः प्रथुः सुक्रतः कर्तृभिर्भूत। इंद्रः महान, महान इंद्रः महान। कथम महान? इंद्रः नृवत् चरेखानि प्रा। नृवत् नृणा तद्वत् नृवत्। किं भवति? एकं सूत्रं वर्तते, तेन तुल्यं क्रियाचेत् बतिः। तेन तुल्यं क्रियाचेत् बतिः। तो बतु प्रत्यय, बति प्रत्ययः बत्। तन्नृवत् नृसमः, मनुष्य समः। इंद्रः नृवत्। किं नृवत्? मनुष्यवत् किं वर्तते? चरे उतिद्वरः अमीनः। नृवत् असौ यथा मनुष्यः, मनुष्याणाम् आवाहनं भवति, मनुष्याणां निमन्त्रणं भवति, आमन्त्रणं भवति। स्वागताय यथा स्वागते कस्यापि आवाहनं भवति मञ्चे, असौ जनः नाम न उद्घोषं श्रुत्वा सद्य एव मञ्चस्थः जायति। तद्वदेव यदा इन्द्रस्य आवाहनम् अस्माभिः विधीयते। स इन्द्रः नृवत् महा इन्द्रो नृवदाचरेखानि प्रा उतद्विवरः अमीनः। नृवत् असौ महेन्द्रं गृह्णाति। महेन्द्र देवता अस्य गृह्णाति। संहिता आहूयमानः आगच्छति। महान् यथा मनुष्यवत्, मनुष्यः यथा आगच्छति तद्वदेव इन्द्रः अपि आगत्य जजमानस्य सकलम् अभिलषितं मनोभिलषितं कामं पूरयति। तस्मात् नृवत्। अतः उदुत्यं द्वितीयः मंत्रविकल्पः महा इन्द्रो इति अत्र द्वितीयः अपि मंत्रः वर्तते। महा इन्द्रो ओजसा पर्जन्यो वृष्टिमा इव। असौ महान् इन्द्रः वर्तते। बलेन स्वयमेव स्वकीयेन बलेन वर्धितः अस्ति। अग्रे अग्नेनय सुपथाराय अस्मान् मंत्रः अस्ति। अग्नेनय सुपथा, हे अग्ने शोभनेन मार्गेण अस्मान् नय। निप्लापने शोभनेन मार्गेण आग्निध्रम् आग्निध्रिये अग्ने नयति। ततः ब्राह्मणमद्य विदेयं पितृमन्तं पैतृमत्यं रखिमारखेय गुंसुधातु दक्षिणम्।
अस्मद्राता देवता गच्छत प्रदाता रमा विशत। कश्चित् दाता यजमानः यद् ददाति कस्मै ददाति कथं ददाति को हेतुः दाने। अत्र श्रुति वदति अस्मद्राता देवता गच्छत। अस्मद्राता रादाने हे दक्षिणाः गच्छ अस्माभिः रातः दत्ताः अस्माभिः यजमानैः दत्ताः राताः दक्षिणात्वेन दत्ताः। तो देवाः देवता गच्छत देवत्रा गच्छत अस्मद्राता गच्छत देवत्रा अस्मद्राता देवता गच्छत प्रदेवत्रा गच्छत प्रदाता रमाविशत। तो देवत्रा गच्छत ततो अनन्तरं गच्छत देवान् प्रति गच्छत। देवत्रा गच्छत देवान् प्रति। यजमानः साक्षात् ब्राह्मणे न ददाति ब्राह्मणाय न ददाति अपितु देवान् प्रति समर्पयति देवाय ददाति। असौ देवः पुनः यजमानस्य दानं स्वीकृत्य तो मरणानन्तरम् उतवा अस्मिन्नेव जन्मनि तस्य तो वैवर्धने विवर्धनेन बहुधा संपादनेन पुनः पुनः पौन्येन फलं प्रयच्छति। तस्मात् अस्मद्राता देवत्रा गच्छत प्रदातारमाविशत। प्रदातारमेव गच्छति पुनः। तस्मात् अग्नये त्वामस्जम् अन्ते कथयति कः कस्मै ददाति। यजमानस्य यदि अहंकारः भवति अहं ददामि श्रुति वदति नैव अहम् अस्मै ब्राह्मणाय ददामि। ब्राह्मणः यदि चेत् कथयति अहं गृह्णामि न तो दाता यजमानः वर्तते न च गृहीता ब्राह्मणः वर्तते। तस्मात् मंत्रः अस्ति कोदात् कस्मा अदात् कामो दात् कामाया दात् कामो दाता कामः प्रतिगृहीता कामैतत्ते। कोदात् कस्मा अदात् कामो दात् कामाया दात् कामो दाता कामः प्रतिगृहीता कामैतत्ते। न कश्चिदपि कस्मै ददाति। कामः देवतास्य मंत्रस्य देवता कामः कामदेवता कामः एव देवता वर्तते अस्य मंत्रस्य। कामः एव ददाति कामः एव प्रतिगृह्णाति। दाता प्रतिगृहीता च काम एव वर्तते। अतः न तत्र अहंकार बुद्धिः करणीय अहंकारः नैव स्थापनीयः। न नरो अदात् न कः नर अदात् कस्मै नराय अदात्। तो प्रश्नद्वयस्य उत्तरम् आह कामो अदात् कामाय। कामः कामाय अदात् दत्तवान्। अनेन प्रकारेण सप्तमाध्यायस्य सारांशः सम्पन्नः। नमो भगवते वासुदेवाय।